तच्छम्योराणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे पादाల మీద పోస్తారు తల మీద ఓం శాంతి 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 सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् ఇక్కడ కూర్చుంటా కనిపించదు स भूमिं विश्वतो मृत्वाम् अत्यदिष्टदिशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वशेषानः यदन्नेनातिरोहति अनिण्डि एतावानस्य महिमान् अतो जायाङ्गश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्य मृतं दिवि त्रिपादोर्ध्व उदय पुरुषः पादोऽस्येह भवात् पुनः विश्वज्ञ क्रामत् ततो विश्वं यक्रामत् शासनानसने अपि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यनिश्चतः पश्चात् भूमिमदो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्म शरद्रविः सप्तास्यासन् परिदयः त्रिसप्तसमिदः कृताः देवाय यज्ञं दन्वानः अवत्नं पुरुषं वसुम् तं यज्ञं बर्हिषि प्रोक्षन्न पुरुषं तालिपट्टु कलपेट्टद्दु जाग्रत्त तेन देवा अयजन्त साध्यातृषयश्चये तस्मात् यज्ञात् सर्वभूतः संवृतं मृषधाज्यं पशुगुस्ता पशुगुस्तागुश्चक्रे वायुव्यान् अरण्यान् ग्राम्याश्चये तस्मात् यज्ञात् सर्वभूतः దీని వాసన వల్ల దగ్గు संवृतं मृडधाज्यं पशुगुस्तागुश्चक्रे वायुव्यान् अरण्यान् ग्राम्याश्चये ఈ సౌండ్ లేని దానికి ఎందుకై మైక్ ఎత్తి దెబ్బల కొట్ట పడే అడబడే వద్దువా సంవృతం మృడధాజ్యం బాబా నువ్వు బై